इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना केरले अनेकानि विकासपरियोजनानि उद्घाटितानि, नूतनाश्च रेलयानसेवाः ध्वजप्रदर्शनपूर्वकं समारब्धाः। एनडीए सर्वकारः सम्पर्कक्षेत्रे विज्ञाने नवीनतायां स्वास्थ्यसेवायां च महत्वपूर्णं निवेशं कुर्वन् अस्ति इति सः उक्तवान्। आगामिषु 18 मासेषु भारतं स्वकीयं मोबाइल ब्रांड इति प्रवर्तयिष्यति इत्यकथयत् सूचना तन्त्रज्ञानमन्त्री अश्विनी वैष्णवः। दावोस नगरे पर्यावरण अनुकूल परिवहनस्य हरित विमानयानस्य च क्षेत्रे सहकारं वर्धयितुं भारत यूरोपीय संघौ सहमतौ स्तः। पाश्चात्य विक्षोभेन सम्पूर्णे उत्तरभारते दीर्घकालात् स्थापितः शुष्ककालः समापितः। जम्मूकश्मीरस्य हिमाचलप्रदेशस्य उत्तराखण्डस्य च केषुचित् भागेषु वर्षया सह हिमपातः अभवत्। अपि च क्रिकेट क्रीडायाम् अद्य सायंकाले रायपुरनगरे 5 T20 अन्ताराष्ट्रिय श्रृंखलायाः द्वितीयक्रीडायां भारतं न्यूजीलैंड देशेन सह क्रीडिष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य केरलराज्यस्य तिरुवनन्तपुरम नगरे विविध विकासपरियोजनाः उद्घाटिताः, नूतनानां रेलयानसेवानां च ध्वजप्रदर्शनपूर्वकं शुभारम्भो विहितः। श्रीमोदी पीएम स्वनिधि क्रेडिट कार्ड इत्यमुमपि उद्घाटितवान्। 1,00,000-अधिकेभ्यः लाभार्थिभ्यः पीएम स्वनिधि ऋणस्य वितरणम् अकरोत्। श्रीमोदी 3 अमृत भारत एक्सप्रेस रेलयानानि, 1 यात्रिकरेलयानम् आहत्य 4 नूतनाः रेलयानसेवाः उद्घाटितवान्। एतदतिरिच्य सः CSIRNIIST इति नवान्वेषणस्य, तन्त्रज्ञानस्य, उद्यमशीलतायाः च केन्द्रस्य शिलान्यासमपि कृतवान्। सः नगरस्य श्री चित्र तिरुनाळ आयुर्विज्ञान प्रौद्योगिकी संस्थाने अत्याधुनिकस्य रेडियो सर्जरी केन्द्रस्य शिलान्यासमपि कृतवान्। सः नूतनस्य पूजप्पुर मुख्य पत्रकार्यालयस्य उद्घाटनम् अकरोत्। तिरुवनन्तपुरम नगरे जनसमूहं सम्बोधयन् प्रधानमन्त्री मोदी अवदत् यत् एनडीए सर्वकारः सम्पर्कं, विज्ञानं तथा नवान्वेषणं, स्वास्थ्यसेवायां च महद्विनिवेशं कुर्वन् अस्ति। प्रधानमन्त्री मोदी अवदत् यत् सम्पूर्णः देशः विकसित भारत इत्यस्य लक्ष्यं प्रति संयुक्तरूपेण कार्यं कुर्वन् अस्ति। सः इत्यपि अवदत् यत् केन्द्रसर्वकारः गत 11 वर्षेभ्यः नगरीय संरचनायाः विषये बहु निवेशं कुर्वन् अस्ति। केरला के विकास के लिए केंद्र सरकार के प्रयासों को नई गति मिली है। आज से केरला में रेल कनेक्टिविटी और सशक्त हुई है। तिरुवनंतपुरम को देश का बड़ा स्टार्टअप हब बनाने के लिए पहल हुई है। आज पीएम स्वनिधि क्रेडिट कार्ड लॉन्च किया गया है। इससे देश भर के रेहड़ी, ठेले, फुटपाथ पर काम करने वाले साथियों को लाभ होगा। आयकर मूल्येषु कृतपरिष्काराणाम् उल्लेखं कुर्वन् प्रधानमन्त्री अवदत् यत् केरलीय मध्यमवर्गस्य जनाः अपि आयकरमुक्तेः लाभान् प्राप्तवन्तः। केन्द्रसर्वकारः मूलस्तरे बैंकिंग इति वित्तकोषीय सेवाः प्रदातुम् अत्यन्तं प्रयतमानः अस्ति। अनेनैव जनाः बहु सुलभतया वित्तकोषात् ऋणं प्राप्तुं समर्थाः अभवन्। गरीब परिवारों का बिजली का बिल बचे, इसके लिए पीएम सूर्यघर मुफ्त बिजली योजना शुरू की गई है। गरीबों को आयुष्मान भारत से 5 लाख रुपए का फ्री हेल्थ ट्रीटमेंट मिल रहा है। नारी शक्ति की स्वास्थ्य सुरक्षा के लिए मातृ वंदना योजना जैसी स्कीम बनाई गई है। अनन्तरं प्रधानमन्त्रिणा नरेन्द्रमोदिना तिरुवनन्तपुरम नगरे जनसभायां भाजपेति दलस्य कार्यकर्तारः सम्बोधिताः। तिरुवनन्तपुरम नगर निगम निर्वाचने भाजपेति दलस्य विजयेन वाम जनतान्त्रिक संघः, संयुक्त जनतान्त्रिक संघः इत्येतयोः दशकानाम् उपेक्षायाः समाप्तिः, विकासस्य, सुशासनस्य च नवयुगस्य आरम्भः अभवदिति सः सूचितः। केरल में दोनों की मिली भगत है। 5 साल तुम बैठो, फिर 5 साल हम आएंगे,
न हम तुम्हें परेशान करेंगे, न तुम हमें परेशान करोगे। अगर केरला को बचाना है तो एलडीएफ यूडीएफ की इस जोड़ी को तोड़ना ही होगा और परिवर्तन लाना ही होगा। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सम्मेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। सूचना प्रौद्योगिकी मंत्री अश्विनी वैष्णवः अकथयत् यत् आगामिषु 18 मासेषु भारतं स्वदेशप्रणाल्या निर्मितस्य मोबाइल ब्रांड इत्यस्य उद्घाटनं करिष्यति। श्री वैष्णवः दावोस इत्यत्र वर्ल्ड इकोनॉमिक फोरम इत्यस्य उपवेशनावसरे इमां सूचनां प्रायच्छत्। श्री वैष्णवः प्रावोचत् यत् भारते एकं बृहत्तमम् इलेक्ट्रॉनिक्स इकोसिस्टम इत्येतत् अस्ति। सहैव अधुना समयः समागच्छत् यदा भारतस्य पार्श्वे स्वदेशी प्रणाल्या विकसितः मोबाइल इति जङ्गमदूरभाषः अवश्यमेव भवेदिति। तेन प्रोक्तं यत् वर्ल्ड इकोनॉमिक फोरम इत्यस्य उपवेशनावधौ भारतेन पूर्णरूपेण विकसिततन्त्रैः सह महत्वपूर्णोपवेशनानि समायोजितानीति। नवीकरणीय ऊर्जा मंत्री प्रहलाद जोशी इत्येषः अकथयत् यत् भारतस्य ऊर्जा परिवर्तनेन औद्योगीकरणाय वृत्त्यवसरसृजनाय वैश्विकप्रतिस्पर्धायै च गतिः प्रदीयते। येन विकासशील अर्थव्यवस्थायुतराष्ट्रेभ्यः एकः आदर्शः प्रस्तूयते। दावोस इत्यत्र वर्ल्ड इकोनॉमिक फोरम इत्यस्मिन् एनर्जी द ग्रेट फंडिंग गैप इत्यस्मिन् विषये एकम् उच्चस्तरीयं सत्रं सम्बोधयन् मन्त्रिवर्यः प्रोक्तवन्तः यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे भारतेन क्लीन एनर्जी इत्येतत् जनाधारित विकासान्दोलनरूपेण परिवर्तितमस्तीति। भारतं यूरोपीय संघः च परिवहन इकोसिस्टम इत्यस्मिन् यूरोप भारतयोः पारस्परिक सहयोगम् अग्रे वर्धयितुं सहमतौ अभवताम्। ह्यः दावोस इत्यत्र वर्ल्ड इकोनॉमिक फोरम इत्यस्मिन् यूरोपीय संघस्य परिवहन आयुक्तः अपोस्टोलोस इत्यनेन सह वार्तावधौ नागरिक उड्डयन मंत्री के राममोहन नायडू इत्येषः अकथयत् यत् उपवेशने सस्टेनेबल एविएशन फ्यूल, नवाचार पर्यावरणानुकूल परिवहनं, ग्रीन एविएशन चेत्यादिषु विषयेषु प्राथमिकरूपेण चर्चा अभवदिति। केन्द्र सर्वकारेण सार्वजनिक क्षेत्रस्य जनरल इन्शुरेन्स इति संस्थानेभ्यः नेशनल बैंक फॉर एग्रीकल्चर एंड रूरल डेवलपमेंट इत्यस्मै च वेतन संशोधनस्य स्वीकृतिः प्रदत्ता। भारतीय रिजर्व बैंक नाबार्ड इत्यस्य च सेवानिवृत्त कर्मचारिभ्यः निवृत्तिवेतन संशोधनस्य अपि स्वीकृतिः प्रदत्तास्ति। वित्तमन्त्रालयः प्रोक्तवान् यत् अद्य एतैः उपायैः न्यूनातिन्यूनं 22,640,000 कर्मचारिणः 70,500,000 निवृत्तिवेतन उपभोक्तृणः 60,223,000 पारिवारिक निवृत्तिवेतन उपभोक्तृणः च लाभान्विताः भविष्यन्ति। अद्य राष्ट्रिय राजधान्यां कर्तव्यपथि गणतन्त्र दिवसस्य पथसञ्चलनस्य पूर्णाभ्यासः अभवत्। दीर्घकालात् प्रवर्तमानायाः शुष्कतायाः अनन्तरं पाश्चात्य विक्षोभकारणेन जम्मू कश्मीर लद्दाख हिमाचल प्रदेशः उत्तराखण्ड इत्येतेषु प्रदेशेषु वृष्टिः प्रचण्डः हिमपातश्च भवति। भारतीय ऋतुविज्ञान विभागस्य अनुसारं सम्प्रति पश्चिम हिमालय प्रदेशं समीपस्थानि क्षेत्राणि च एकं तीव्रतन्त्रं प्रभावयन्तः सन्ति। पंजाब, हरियाणा, राजस्थान, उत्तर प्रदेश, दिल्ली राष्ट्रिय राजधानी क्षेत्र इत्यादिभिः सह उत्तर पश्चिम भारतस्य समतल प्रदेशेषु अपि मेघगर्जनेन सह सामान्यतः मध्यम वृष्टिः अभवत्। प्रियाः श्रोतारः, अन्ते क्रीडावार्तासु क्रिकेट क्रीडायाः T20 इति संस्करणे अद्य रायपुर नगरस्य शहीद वीर नारायण सिंह अन्ताराष्ट्रिय क्रीडाङ्गणे पञ्च T20 अन्ताराष्ट्रिय शृङ्खलायाः द्वितीया क्रीडा भारत न्यूजीलैंड देशयोर्मध्ये क्रीडिष्यते। प्रतियोगिता सायं 7 आरप्स्यते। नायकस्य सूर्यकुमार यादवस्य नेतृत्वे आरम्भिक क्रीडायाम् 48 धावनाङ्कैः सह भारतेन जयो लब्धः आसीत्। इति वार्ताः।